Each one of my viewers holds a unique and special place in this universe. I want to remind you of your uniqueness and explain the benefits of listening to the Venkateswara Suprabhatam daily. This sacred song can help you connect with the cosmic energy of the universe, enriching your life and spirit. In the celestial realm, as the dawn approached and the sky began to lighten before sunrise, a divine symphony echoed across the heavens. This melodious wake-up call was not merely a heralding of a new day, it was a sacred invitation for the beloved Lord Venkatesh to rise and bless the universe with his divine presence. The gods and sages had already gathered, their hearts brimming with devotion. The revered Lord Rama, son of Kausala and cherished by many, was among the first to stir, urged by the voices calling him a tiger among humans whose duties awaited. Meanwhile, Govinda, he who had the mighty Garuda on his banner and was the consort of the lotus-eyed Lakshmi, was gently beckoned to awaken and spread prosperity across the three worlds. Lakshmi, the universe's maternal deity and ever resident within the heart of Sri Vishnu, stirred at the sweet devotion of her followers who praised her moon-like face and loving nature. Her presence, serene and affectionate, radiated calmness as she graced the serene abode of Vrishachala alongside her beloved Vishnu. As twilight melted into the golden rays of morning, the seven great sages, including Atri, arrived at the feet of the Lord. They carried pristine lotuses from the divine Ganges, intent on worship and reverence. Their actions were mirrored by the gods, Brahma, Subramanya, Indra, and the wise Brahaspati, who praised Vishnu's incarnations and marveled at his cosmic feats. Nature, too, seemed to join in this celestial symphony. A gentle breeze, fragrant with the scent of opening lotuses, wafted through the air. Birds in their cages, particularly the parrots, opened their eyes, offering up songs of morning cheer while feasting on remnants of fruits and sweet payasam. Even Narada, the celestial sage famed for his melodious veena, sang praises, weaving sweet tunes in honor of Vishnu's endless deeds. The cosmos thrummed with life, the bees danced upon the lotuses, the inhabitants of the universe, from the powerful deities like Shiva and Indra to humble worshippers, were united in their purpose, to pay homage to the Lord of Venkatachala, whose very presence sanctified the dawn. In the earthly realms below, joy spilled over as well. The village women rhythmically churned curd, their efforts echoing harmoniously with the chatter of animated morning life. The sun rose higher, casting gentle light upon the devotees, sages, and yogins waiting for the divine darshan. Even the 9 planets stood in attentive service, each one aligned to fulfill their duties as if awaiting the morning assembly. With each passing moment, the twin goddesses Sridevi and Bhudevi, who resided alongside Vishnu, radiated compassion and grace. Their presence emphasized the essence of the natural order and the unity that bound all creation to the divine. As the celestial wake-up concluded, the entire cosmos, from the smallest bee to the mightiest of gods, seemed poised in a sacred moment of anticipation, carried on the wave of countless benedictions echoing across the universe. Lord of Venkatachala, may it be an auspicious dawn to thee. Thus began the day woven with devotion and grace in the abode of the divine. Kausalya Supraja Ram Purva Sandhya Pravartate Uttishta Narasharadul Kartavyam Daivamagnikam Uttishta Govinda Uttishta Garudadvaja Uttishta Kamalakanta Trailokyam Mangalam Kuru Uttishta Govinda Uttishta Garudadvaja Uttishta Kamalakanta Trailokyam Mangalam
भारे है पक्षो विहारिणी मनोहर दिव्य मूर्ते श्री स्वामी निश्रित जनप्रिय दानशीले श्री वेंकटेश दयिते तव सुप्रभातम् तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुख चन्द्रमण्डले विधि शङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथ दयिते दयानिधे तव सुप्रभातमरविन्दलोचने तव सुप्रभातं रविन्दलोचने भवतु प्रसन्नमुख चन्द्रमण्डले विधि शङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथ दयिते दयानिधे अत्यादिसप्त ऋषयसमुपास्य सन्ध्या आकाश सिन्धु कमलानि मनोहराणि आदाय पादयुग मर्चयितुं प्रपन्ना शेषाद्रिशेखर विभो तव सुप्रभातम् भरतं जाननाथ तव षण्मुख वसवाद्या वैदिकमादिचरितं विबुधास्तु वन्ति भाषापति पठति वासरशुद्धिमाला शेषाद्रिशेखर विभो तव सुप्रभातम् ईषत् प्रफुल्ल सरशीरुह नारिकेल पूगल्द्रुमादिसुमनोहर पालिकानाम् आवाति मन्दमानिलः सह दिव्यगन्धैः शेषाद्रिशेखर विभो तव सुप्रभातम् नेत्रयुगमुत्तम पञ्जरस्थाः पात्रवसिष्ठ कदली फलपायसानि भुक्त्वा सलीलमथकेलि शुकाः पठन्ति शेषाद्रिशेखर विभो तव सुप्रभातम् अनिदेवतया दयितानि गमयि कमलादयिनान्नवरं दरये अनिदेवतदर्शमधुरस्वनया वृञ्जरा गायत्यनन्तचरितं तव नारदोऽपि भूत्वा समङ्गमसत् कृतचारुरम्यम् शेषाद्रिशेखर विभो तव सुप्रभातम् तन्द्रावली च मकरन्द रसानुविघ्नञ्जा गायत्यनन्तचरितम् तव नारदोऽपि भाषा समङ्ग्रमसत् कृतचारुरम्यम् शेषाद्रिशेखर विभो तव सुप्रभातम् रावली च मकरन्द रसानुविघ्नञ्जा
सहसेवना योषा गणेन वरदत्तनि विमध्यमाने घोषालयेषु दधिमन्थन तीव्रघोषा रोषात् कलिं विदधते ककुभश्च कुम्भा शेषाद्रिशेखर विभो तव सुप्रभातम् हरिदेवतया तपगुरुनिगमे कमलादये भातपरं तनये हरते दुर्लभावशको पवकुशतकोटिवृतात् स्मरकोटिसमा पद्मेशमित्रशतपत्रगतालीवरगाः हर्तुं श्रियं कुवलयस्य निजाङ्गलक्ष्म्याः भेरीनिनादमिव बिभ्रति तीव्रनादमुं शेषाद्रिशेखर विभो तव सुप्रभातम् हरिदेवतया तपगुरुनिगमे कमलादये भातपरं तनये श्रीमान्नभीष्ट वरदाखिललोकबन्धो श्री श्रीनिवास जगदेवतयेक सिन्धो श्रीदेवता गृह भुजान्तर दिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् हरिदेवतया तपगुरुनिगमे कमलादये भातपरं तनये श्री स्वामी पुष्करिणिकाप्लव निर्मलाङ्गाः श्रेयार्थिनो हर विरिञ्चि सनन्दनाद्याः द्वारे वसन्ति वरनेत्र हतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम् हरिदेवतया तपगुरुनिगमे कमलादये भातपरं तनये हरिदेवतया तपगुरुनिगमे घोषालयेषु घोषालयेषु दधिमन्थन तीव्रघोषा रोषात् कलिं विदधते ककुभश्च कुम्भाः शेषाद्रिशेखर विभो तव सुप्रभातम् हरिदेवतया तपगुरुनिगमे कमलादये आख्यां त्वदीयवसते रदीशं वदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम् तव सुप्रभातम् सेवापरा शिवसुरेश कृशानुधर्म रक्षोऽम्बुनाथ पवमानधनाधिनाथा बद्धाञ्जलि प्रविलसन् निज शीर्षदेशा श्रीवेङ्कटाचलपते तव सुप्रभातम् तव सुप्रभातम् हरिदेवतया तपगुरुनिगमे कमलादये भातपरं तनये हरिदेवतया तपगुरुनिगमे आधीषु ते विहगराज मृगाधिराज नागाधिराज गजराज हयाधिराज स्वस्वाधिका महिमाधिकमर्थयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् तव सुप्रभातम् तया तपगुरुनिगमे कमलादये भातपरं तनये हरिदेवतया तपगुरुनिगमे सूर्येन्दुभौ
बुधवात्पति काव्यशोरी स्वरभानुकेतु दिविशत् परिषत् प्रधानाः त्वत्दासदास चरमावधिदासदासा श्रीवेङ्कटाचलपते तव सुप्रभातम् तव सुप्रभातधूलि हरितस्फुरितोत्तमाङ्गा स्वरभापवर्ग निरपेक्ष निजान्तरङ्गा कल्पागमा कलननयाकुलतां लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् तव सुप्रभातम् हरिचित्तमया कनका विनमकलालयिता कमलामिवते हरिवेङ्कटया कमलालपते तव सुप्रभातम् तव सुप्रभातम् अधिकोद्धो पुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवी परमां श्रयन्तः अधिमर्त्या मनुष्यभुवने महिमाश्रयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् अधिते अटिनाथगतं निगमैकमलादयिमानपदानते सुप्रभातम् श्रीभूमिनायक दयादिगुणामृताब्धे देवादिदेव जगदेक शरण्यमूर्ते श्रीमन्ननन्द करुणादिभिरर्चिताम्रे श्रीवेङ्कटाचलपते तव सुप्रभातम् तव सुप्रभातम् अतिवेदनता श्रीभूमिनायक दयादिगुणामृताब्धे देवादिदेव जगदेक शरण्यमूर्ते श्रीमन्ननन्द गरुडादिभिरर्चिताम्रे श्रीवेङ्कटाचलपते तव सुप्रभातम् तव सुप्रभातम् ते भगवताप पुरुषोत्तम वासुदेव वैकुण्ठ माधव जगदेककाले श्रीवत्स चिह्न शरणागत पारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम् तव सुप्रभातम् अधिवेदनता गन्धर्व पुरुषोत्तम वासुदेव वैकुण्ठ माधव जनार्दन चक्रपाणे श्रीवत्स चिह्न शरणागत पारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम् तव सुप्रभातम् गन्धर्व हर सुन्दर दिव्यमूर्ते कान्ताकुचापुर्वपुटमल लोलदृष्टे कल्याण निर्मल गुणाकर दिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् तव सुप्रभातम् शेषांश राम यदुनन्दन कल्किरूप श्रीवेङ्कटाचलपते तव सुप्रभातम् तव सुप्रभातम् हे लालवन्द घन सार सुगन्धि तीर्थम् दिव्यं वियत्सरिति हेमघट्टेषु पूर्णम्
धृत्वाद्यवैदिक शिखामणयः प्रहृष्टा तिष्ठन्ति वेङ्कटपते तव सुप्रभातम् तव सुप्रभातम् परितं परितं वृषशैलपते हरया कृपया परिपाहि हरे शैलमुदारपते जगताभिमतानि कदानरता हास्वानुदेति विच्चान् सरोरुहाणि सम्पूरयन्ति निनदैः ककुभो विहङ्गाः श्रीवैष्णवाः सत्तत् अमर्थितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कटसुप्रभातम् तव सुप्रभातम् परितं परितं वृषशैलपते हरया कृपया परिपाहि हरे वेङ्कटशैलमुदारपते जगताभिमतानि कदानरता फलदेवतया गणितानि गमे कमलादयितामरं तनये परितं वृषशैलपते हरया कृपया परिपाहि हरे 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 अधिपेतपतं वृषशैलपते बलया कृपया परिपाहि हरे फलदेवतया गनुर्ननः करगुणनः मपराजनः शेषां शरामयतु नन्दनकल्किरूपगुम् श्रीवेङ्कटाचलल्पते तव सुप्रभातम् लालवङ्गघनसार सुगन्धितीर्थम् दिव्यं वियत्सरिति हेमघटेषु पूर्णम् धृत्वाद्यवैदिक शिखामणयः प्रहृष्टा तिष्ठन्ति वेङ्कटपते तव सुप्रभातम् परदेवतया गमितानि गमे कमलादयितान्दपरं कलये परयालवङ्गघनसार सुगन्धितीर्थम् दिव्यं वियत्सरिति हेमघटेषु पूर्णम् धृत्वाद्यवैदिक शिखामणयः प्रहृष्टा तिष्ठन्ति वेङ्कटपते तव सुप्रभातम् परदेवतया गमितानि गमे कमलादयितान्नवरं तनये आस्वानुतेति विच्चानि सरोरुहाणि सम्पूरयन्ति निनदैककुभो विहङ्गा श्रीवैष्णवाः सततमर्थितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कटसुप्रभातम्
परिहं परिकं मठकोलन सिंहवर्णिन स्वामिन् परश्वत्थ बोधन रामचन्द्र